पञ्चदशः सर्गः। स वीक्षमाणस्तत्रस्थो मार्गमाणश्च मैथिलीम् अवेक्षमाणश्च महीं सर्वान् तामन्ववैक्षत। सन्तानकलताभिश्च पादपैरुपशोभितां दिव्यगन्धरसोपेतान् सर्वतः समलङ्कृतां तान् स नन्दनसङ्काशां मृगपक्षिभिरावृतां हर्म्यप्रासादसम्बाधां कोकिलाकुलनिस्वनां काञ्चनोत्पलपद्माभिर्वापीभिरुपशोभितां बह्वासनकुथोपेतां बहुभूमिगृहायुतां सर्वर्तुकुसुमैर्रम्यां फलवद्भिश्च पादपैः पुष्पितानामशोकानां श्रिया सूर्योदयप्रभां प्रदीप्तामिव तत्रस्थो मारुतिः समुदैक्षत। निष्पत्रशाखां विहगैः क्रियमाणामिवासकृत् विनिष्पतद्भिः शतशश्चित्रैः पुष्पावतंसकैः आमूलपुष्पनिचितैरशोकैः शोकनाशनैः पुष्पभारातिभारैश्च स्पृशद्भिरिव मेदिनीं कर्णिकारैः कुसुमितैः किंशुकैश्च सुपुष्पितैः स देशः प्रभया तेषां प्रदीप्त इव सर्वतः। पुन्नागाः सप्तपर्णाश्च चम्पकोद्दालकास्तथा विवृद्धमूला बहवः शोभन्ते स्म सुपुष्पिताः। शातकुम्भनिभाः केचित् केचिदग्निशिखोपमाः नीलाञ्जननिभाः केचित् तत्राशोकाः सहस्रशः। नन्दनं विविधोद्यानं चित्रं चैत्ररथं यथा अतिवृत्तमिवाचिन्त्यं दिव्यं रम्यं श्रियावृतं द्वितीयमिव चाकाशं पुष्पज्योतिर्गणायुतं पुष्परत्नशतैश्चित्रं द्वितीयं सागरं यथा सर्वर्तुपुष्पैर्निचितं पादपैर्मधुगन्धिभिः नानानिनादैरुद्यानं रम्यं मृगगणैर्द्विजैः अनेकगन्धप्रवहं पुण्यगन्धं मनोरमं शैलेन्द्रमिव गन्धाढ्यं द्वितीयं गन्धमादनम् अशोकवनिकायां तु तस्यां वानरपुङ्गवः। स ददर्श विदूरस्थं चैत्यप्रासादमुच्छ्रितं मध्ये स्तम्भसहस्रेण स्थितं कैलासपाण्डुरं प्रवाळकृतसोपानं तप्तकाञ्चनवेदिकं मुष्णन्तमिव चक्षूंषि द्योतमानमिव श्रिया विमलं प्रांशुभावत्वादुल्लिखन्तमिवाम्बरम् ततो मलिनसंवीतान् राक्षसीभिः समावृताम् उपवासकृशान् दीनान् निःश्वसन्तीं पुनः पुनः। ददर्श शुक्लपक्षादौ चन्द्ररेखामिवामलां मन्दप्रख्यायमानेन रूपेण रुचिरप्रभां पिनद्धान् धूमजालेन शिखामिव विभावसोः पीतेनैकेन संवीतां क्लिष्टेनोत्तमवाससा सपङ्कामनलङ्कारां विपद्मामिव पद्मिनीं व्रीडितां दुःखसन्तप्तां परिम्लानां तपस्विनीं ग्रहेणाङ्गारकेणेव पीडितामिव रोहिणीम् अश्रुपूर्णमुखीं दीनां कृशामनशनेन च शोकध्यानपरां दीनां नित्यं दुःखपरायणां प्रियञ्जनमपश्यन्तीं पश्यन्तीं राक्षसीगणं स्वगणेन मृगीं हीनां श्वगणाभिवृतामिव नीलनागाभयावेण्या जघनङ्गतयैकया। नीलया नीरदापाये वनराज्या महीमिव। सुखार्हान् दुःखसन्तप्तां व्यसनानामकोविदाम्। तान् समीक्ष्य विशालाक्षीमधिकं मलिनां कृशां। तर्कयामास सीतेति कारणैरुपपादिभिः। ह्रियमाणा तदा तेन रक्षसा कामरूपिणा। यथा रूपा हि दृष्टा वै तथा रूपेयमङ्गना। पूर्णचन्द्राननान् शुभ्रूं चारुवृत्तपयोधराम्। कुर्वतीं प्रभया देवीं सर्वावितिमिरादिशः। तान्नीलकेशीं बिम्बोष्ठीं सुमध्यां सुप्रतिष्ठितां। सीतां पद्मपलाशाक्षीं मन्मथस्य रतिं यथा। इष्टान् सर्वस्य जगतः पूर्णचन्द्रप्रभामिव। भूमौ सुतनुमासीनां नियतामिव तापसीं। निःश्वासबहुलां भीरुं भुजगेन्द्रवधूमिव। शोकजालेन महता विततेन न राजतीं। संसक्तान् धूमजालेन शिखामिव विभावसोः। तान् स्मृतिमिव सन्दिग्धामृद्धिं निपतितामिव। विहतामिव च श्रद्धामाशां प्रतिहतामिव। सोपसर्गां यथा सिद्धिं बुद्धिं सकलुषामिव। अभूतेनापवादेन कीर्तिं निपतितामिव। रामोपरोधव्यथितान् रक्षोहरणकर्षिताम्। अबलां मृगशावाक्षीं वीक्षमाणां ततस्ततः। बाष्पाम्बुपरिपूर्णेन कृष्णवक्राक्षिपक्ष्मणा। वदनेनाप्रसन्नेन निःश्वसन्तीं पुनः पुनः। मलपङ्कधरां दीनां मण्डनार्हाममण्डितां। प्रभां नक्षत्रराजस्य कालमेघैरिवावृतां। तस्य सन्दिदिहे बुद्धिर्मुहुः सीतां निरीक्ष्यतु। आम्नायानामयोगेन विद्यां प्रशिथिलामिव। दुःखेन बुबुधे सीतां हनुमाननलङ्कृतां। संस्कारेण यथा हीनां वाचमर्थान्तरङ्गतां। तान् समीक्ष्य विशालाक्षीं राजपुत्रीमनिन्दितां। तर्कयामास सीतेति कारणैरुपपादिभिः। वैदेह्या यानि चाङ्गेषु तदा रामोऽन्वकीर्तयत्। तान्याभरणजालानि गात्रशोभीन्यलक्षयत्। सुकृतौ कर्णवेष्टौ च श्वदंष्ट्रौ च सुसंस्थितौ। मणिविद्रुमचित्राणि हस्तेष्वाभरणानि च। श्यामानि चिरयुक्तत्वात् तथा संस्थानवन्ति च। तान्यैवेतानि मन्येऽहं यानि रामोऽन्वकीर्तयत्। तत्र यान्यवहीनानि तान्यहं नोपलक्षये। यान्यस्यानावहीनानि तानीमानि न संशयः। पीतं कनकपट्टाभं स्रस्तं तद्वसनं शुभम्। उत्तरीयन्नगासक्तं तदा दृष्टं प्लवङ्गमैः। भूषणानि च मुख्यानि दृष्टानि धरणीतले। अनयैवापविद्धानि स्वनवन्ति महान्ति च। इदं चिरगृहीतत्वाद्वसनं क्लिष्टवत्तरम्। तथापि नूनं तद्वर्णं तथा श्रीमद्यथेतरत्। इयं कनकवर्णाङ्गी रामस्य महिषी प्रिया। प्रणष्टापि सती यास्य मनसो न प्रणश्यति। इयं सा यत्कृते रामश्चतुर्भिः परितप्यते। कारुण्येनानृशंस्येन शोकेन मदनेन च। स्त्रीप्रणष्टेति कारुण्यादाश्रितेत्यानृशंस्यतः। पत्नी नष्टेति शोकेन प्रियेति मदनेन च। अस्या देव्या यथा रूपमङ्गप्रत्यङ्गसौष्ठवम्। रामस्य च यथा रूपं तस्येयमसिते क्षणा। अस्या देव्या मनस्तस्मिंस्तस्य चास्यां प्रतिष्ठितं। तेनेयं स च धर्मात्मा मुहूर्तमपि जीवति। दुष्करं कृतवान् रामो हीनो यदनया प्रभुः। धारयत्यात्मनो देहं न शोकेनावसीदति। दुष्करं कुरुते रामो य इमां मत्तकाशिनीं। सीतां विना महाबाहुर्मुहूर्तमपि जीवति। एवं सीतां तदा दृष्ट्वा हृष्टः पवनसम्भवः। जगाम मनसा रामं प्रशशंस च तं प्रभुम्। इत्यार्षे श्रीमद्रामायणे सुन्दरकाण्डे पञ्चदशः सर्गः। षोडशः सर्गः। प्रशस्यतु प्रशस्तव्यान् सीतां तां हरिपुङ्गवः। गुणाभिरामं रामं च पुनश्चिन्तापरोऽभवत्। समुहूर्तमिव ध्यात्वा बाष्पपर्याकुलेक्षणः। सीतामाश्रित्य तेजस्वी हनूमान् विललापः। मान्या गुरुविनीतस्य लक्ष्मणस्य गुरुप्रिया। यदि सीतापि दुःखार्ता कालो हि दुरतिक्रमः। रामस्य व्यवसायज्ञा लक्ष्मणस्य च धीमतः। नात्यर्थं क्षुभ्यते देवी गङ्गेव जलदागमे। तुल्यशीलवयोवृत्तां तुल्याभिजनलक्षणां। राघवोऽर्हति वैदेहीं तञ्चेयमसिते क्षणा। तां दृष्ट्वा नवहेमाभान् लोककान्तामिव श्रियम्। जगाम मनसा रामं वचनं चेदमब्रवीत्। अस्या हेतोर्विशालाक्ष्या हतो वाली महाबलः। रावणप्रतिमो वीर्ये कबन्धश्च निपातितः। विराधश्च हतः सङ्ख्ये राक्षसो भीमविक्रमः। वने रामेण विक्रम्य महेन्द्रेणेव शम्बरः। 14 सहस्राणि रक्षसां भीमकर्मणां। निहतानि जनस्थाने शरैरग्निशिखोपमैः। खरश्च निहतः सङ्ख्ये त्रिशिराश्च निपातितः। दूषणश्च महातेजा रामेण विदितात्मना। ऐश्वर्यं वानराणां च दुर्लभं वालिपालितम्। अस्या निमित्ते सुग्रीवः प्राप्तवान् लोकसत्कृतम्। सागरश्च मया क्रान्तः श्रीमान् नदनदीपतिः। अस्या हेतोर्विशालाक्ष्याः पुरी चेयमवेक्षिता। यदि रामः समुद्रान्तां मेदिनीं परिवर्तयेत्। अस्याः कृते जगच्चापि युक्तमित्येव मे मतिः। राज्यं वा त्रिषु लोकेषु सीता वा जनकात्मजा। त्रैलोक्यराज्यं सकलं सीताया नाप्नुयात् कलाम्। इयं सा धर्मशीलस्य मैथिलस्य महात्मनः। सुता जनकराजस्य सीता भर्तृदृढव्रता। उत्थिता मेदिनीं भित्त्वा क्षेत्रे हलमुखक्षते। पद्मरेणुनिभैः कीर्णा शुभैः केदारपांसुभिः। विक्रान्तस्यार्यशीलस्य संयुगेष्वनिवर्तिनः। स्नुषा दशरथस्यैषा ज्येष्ठा राज्ञो यशस्विनी। धर्मज्ञस्य कृतज्ञस्य रामस्य विदितात्मनः। इयं सा दयिता भार्या राक्षसी वशमागता। सर्वान् भोगान् परित्यज्य भर्तृस्नेहबलात्कृता। अचिन्तयित्वा दुःखानि प्रविष्टा निर्जनं वनम्। सन्तुष्टा फलमूलेन भर्तृशुश्रूषणे रता। या परां भजते प्रीतिं वनेऽपि भवने यथा। सेयं कनकवर्णाङ्गी नित्यं सुस्मितभाषिणी। सहते यातनामेतामनर्थानामभागिनी। इमां तु शीलसम्पन्नां द्रष्टुमर्हति राघवः। रावणेन प्रमथितां प्रपामिव पिपासितः। अस्या नूनं पुनर्लाभाद्राघवः प्रीतिमेष्यति। राजा राज्यपरिभ्रष्टः पुनः प्राप्येव मेदिनी। कामभोगैः परित्यक्ता हीना बन्धुजनेन च। धारयत्यात्मनो देहं तत्समागमकाङ्क्षिणी। नैषा पश्यति राक्षस्यो नीमान् पुष्पफलद्रुमान्। एकस्थहृदया नूनं राममेवानुपश्यति। भर्ता नाम परन्नार्या भूषणं भूषणादपि। एषा तु रहिता तेन भूषणार्हा न शोभते। दुष्करं कुरुते रामो हीनो यदनया प्रभुः। धारयत्यात्मनो देहं न दुःखेनावसीदति। इमामसितकेशान्तां शतपत्रनिभेक्षणां। सुखार्हान् दुःखितान् दृष्ट्वा ममापि व्यथितं मनः। क्षतिक्षमा पुष्करसन्निभाक्षी। या रक्षिता राघवलक्ष्मणाभ्यां। सा राक्षसीभिर्विकृते क्षणाभिः। संरक्ष्यते सम्प्रति वृक्षमूले। हिमहतनलिनीव नष्टशोभा। व्यसनपरम्परया निपीड्यमाना। सहचररहितेव चक्रवाकी। जनकसुता कृपणां दशां प्रपन्ना। अस्या हि पुष्पावनताग्रशाखाः। शोकं दृढं वै जनयन्त्यशोकाः। हिमव्यपायेन च शीतरश्मिः। अभ्युत्थितो नैकसहस्ररश्मिः। इत्येवमर्थं कपिरन्ववेक्ष्य। सीतेयमित्येव निविष्टबुद्धिः। संश्रित्य तस्मिन्निषसादवृक्षे। बलिहरीणां ऋषभस्तरस्वी। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे षोडशः सर्गः। सप्तदशः सर्गः। ततः कुमुदषण्डाभो निर्मलं निर्मलोदयः। प्रजगामनभश्चन्द्रो हंसो नीलमिवोदकम्। साचिव्यमिव कुर्वन् स प्रभया निर्मलप्रभः। चन्द्रमा रश्मिभिः शीतैः सिषेवे पवनात्मजम्। स ददर्श ततः सीतां पूर्णचन्द्रनिभाननां। शोकभारैरिवन्यस्तां भारैर्नावमिवाम्भसि। दिदृक्षमाणो वैदेहीं हनुमान् मारुतात्मजः। स ददर्श विदूरस्था राक्षसीर्घोरदर्शनाः। एकाक्षीमेककर्णां च कर्णप्रावरणां तथा। अकर्णां शङ्कुकर्णां च मस्तकोच्छ्वासनासिकाम्। अतिकायोत्तमाङ्गीं च तनुदीर्घशिरोधरां। ध्वस्तकेशीं तथा केशीं केशकम्बलधारिणीं। लम्बकर्णललाटां च लम्बोदरपयोधरां। लम्बोष्ठीं चुबुकोष्ठीं च लम्बास्यान् लम्बजानुकाम्। ह्रस्वान् दीर्घान् तथा कुब्जां विकटां वामनान् तथा। कराळां भुग्नवक्त्रां च पिङ्गाक्षीं विकृताननाम्। विकृताः पिङ्गळाः काळीः क्रोधनाः कलहप्रियाः। कालायसमहाशूलकूटमुद्गरधारिणीः। वराहमृगशार्दूलमहिषाजशिवामुखीः। गजोष्ट्रहयपादीश्च निखातशिरसोपराः। एकहस्तैकपादाश्च खरकर्ण्यश्वकर्णिकाः। गोकर्णीर्हस्तिकर्णीश्च हरिकर्णीस्तथा पराः। अतिनासाश्च तिर्यङ्नासा विनासिकाः। गजसन्निभनासाश्च ललाटोच्छ्वासनासिकाः। हस्तिपादा महापादा गोपादाः पादचूलिकाः। अतिमात्रशिरोग्रीवा अतिमात्रकुचोदरीः। अतिमात्रास्य नेत्राश्च दीर्घजिह्वानखास्तथा। अजामुखीर्हस्तिमुखीर्गोमुखीः सूकरीमुखीः। हयोष्ट्रखरवक्त्राश्च राक्षसीर्घोरदर्शनाः। शूलमुद्गरहस्ताश्च क्रोधनाः कलहप्रियाः। कराळाधूम्रकेशीश्च राक्षसीर्विकृताननाः। पिबन्तीः सततं पानं सदा मांससुराप्रियाः। मांसशोणितदिग्धाङ्गीर्मांसशोणितभोजनाः। ताददर्शकपिश्रेष्ठो रोमहर्षणदर्शनाः। स्कन्धवन्तमुपासीनाः परिवार्य वनस्पतिम्। तस्याधस्ताच्च तां देवीं राजपुत्रीमनिन्दिताम्। लक्षयामास लक्ष्मीवान् हनुमान् जनकात्मजाम्। निष्प्रभां शोकसन्तप्तां मलसङ्कुलमूर्धजाम्। क्षीणपुण्याञ्च्युतां भूमौ तारां निपतितामिव। चारित्रव्यपदेशाढ्यां भर्तृदर्शनदुर्गताम्। भूषणैरुत्तमैर्हीनां भर्तृवात्सल्यभूषणाम्। राक्षसाधिपसंरुद्धां बन्धुभिश्च विनाकृतां। वियूथां सिंहसंरुद्धां बद्धां गजवधूमिव। चन्द्ररेखां पयोदान्ते शारदाभ्रैरिवावृताम्। क्लिष्टरूपामसंस्पर्शादयुक्तामिव वल्लकीम्। सीतां भर्तृवशे युक्तामयुक्तां राक्षसीवशे। अशोकवनिकामध्ये शोकसागरमाप्लुताम्। ताभिः परिवृतां तत्र सग्रहामिव रोहिणीम्। ददर्श हनुमान् देवीं लतामकुसुमामिव। सामलेन च दिग्धाङ्गी वपुषा चाप्यलङ्कृता। मृणालीपङ्कदिग्धेव विभाति च न भाति च। मलिनेन तु वस्त्रेण परिक्लिष्टेन भामिनीं। संवृतां मृगशावाक्षीं ददर्श हनुमान् कपिः। तां देवीं दीनवदनामदीनां भर्तृतेजसा। रक्षितां स्वेन शीलेन सीतामसितलोचनाम्। तां दृष्ट्वा हनुमान् सीतां मृगशावनिभेक्षणां। मृगकन्यामिव त्रस्तां वीक्षमाणां समन्ततः। दहन्तीमिव निःश्वासैर्वृक्षान् पल्लवधारिणः। सङ्घातमिव शोकानां दुःखस्योर्मिमिवोत्थिताम्। तां क्षमां सुविभक्ताङ्गीं विनाभरणशोभिनीं। प्रहर्षमतुलं लेभे मारुतिः प्रेक्ष्य मैथिलीम्। हर्षजानि च सोऽश्रूणि तां दृष्ट्वा मदिरेक्षणाम्। मुमुचे हनुमांस्तत्र नमश्चक्रे च राघवम्। नमस्कृत्वा च रामाय लक्ष्मणाय च वीर्यवान्। सीतादर्शनसंहृष्टो हनुमान् संवृतोऽभवत्। इत्यार्षे श्रीमद्रामायणे सुन्दरकाण्डे सप्तदशः सर्गः। अष्टादशः सर्गः। तथा विप्रेक्ष्यमाणस्य वनं पुष्पितपादपं विचिन्वतश्च वैदेहीं किञ्चिच्छेषा निशाभवत्। षडङ्गवेदविदुषां क्रतुप्रवरयाजिनां शुश्रावब्रह्मघोषांश्च सविरात्रे ब्रह्मरक्षसाम्। अथ मङ्गलवादित्रशब्दैः श्रुतिमनोहरैः प्राबुध्यत महाबाहुर्दशग्रीवो महाबलः। विबुध्यतु यथाकालं राक्षसेन्द्रः प्रतापवान्। स्रस्तमाल्याम्बरधरो वैदेहीमन्वचिन्तयत्। भृशन्नियुक्तस्तस्याञ्च मदनेन मदोत्कटः। न स तं राक्षसः कामं शशाकात्मनि गूहितुं। स सर्वाभरणैर्युक्तो बिभ्रच्छ्रियमनुत्तमां। तां नगैर्बहुभिर्जुष्टां सर्वपुष्पफलोपगैः। वृतां पुष्करिणीभिश्च नानापुष्पोपशोभितां। सदा मदैश्च विहगैर्विचित्रां परमाद्भुताम्। ईहामृगैश्च विविधैर्जुष्टां दृष्टिमनोहरैः। वीधीः सम्प्रेक्षमाणश्च मणिकाञ्चनतोरणाः। नानामृगगणाकीर्णां फलैः प्रपतितैर्वृताम्। अशोकवनिकामेव प्राविशत्सन्ततद्रुमाम्। अङ्गनाशतमात्रन्तु तं व्रजन्तमनुव्रजत्। महेन्द्रमिव पौलस्त्यं देवगन्धर्वयोषितः। दीपिकाः काञ्चनीः काश्चिज्जगृहुस्तत्र योषितः। वालव्यजनहस्ताश्च तालवृन्तानि चापराः। काञ्चनैरपि भृङ्गारैर्जह्रुः सलिलमग्रतः। मण्डलाग्रान् बृसीश्चापि गृह्यान्याः पृष्ठतो ययुः। काचिद्रत्नमयीं स्थालीं पूर्णां पानस्य भामिनी। दक्षिणा दक्षिणेनैव तदा जग्राहपाणिना। राजहंसप्रतीकाशं छत्रं पूर्णशशिप्रभं। सौवर्णदण्डमपरा गृहीत्वा पृष्ठतो ययौ। निद्रामदपरीताक्ष्यो रावणस्योत्तमाः स्त्रियः। अनुजग्मुः पतिं वीरं घनं विद्युल्लता इव। व्याविद्धहारकेयूराः समामृदितवर्णकाः। समागलितकेशान्ताः सस्वेदवदनास्तथा। घूर्णन्त्यो मदशेषेण निद्रया च शुभाननाः। स्वेदक्लिष्टाङ्गकुसुमाः सुमाल्याकुलमूर्धजाः। प्रयान्तन्नैरृतपतिं नार्यो मदिरलोचनाः। बहुमानाच्च कामाच्च प्रिया भार्यास्तमन्वयुः। स च कामपराधीनः पतिस्तासां महाबलः। सीतासक्तमना मन्दो मन्दाञ्चितगतिर्बभौ। ततः काञ्ची निनादञ्च नूपुराणां च निस्वनं शुश्राव परमस्त्रीणां सकपिर्मारुतात्मजः। तञ्चाप्रतिमकर्माणमचिन्त्य बलपौरुषं द्वारदेशमनुप्राप्तं ददर्श हनुमान् कपिः। दीपिकाभिरनेकाभिः समन्तादवभासितं गन्धतैलावसिक्ताभिर्ध्रियमाणाभिरग्रतः। कामदर्पमदैर्युक्तं जिह्मताम्रायते क्षणं समक्षमिव कन्दर्पमपविद्धशरासनं। मथितामृतफेनाभमरजो वस्त्रमुत्तमं सलीलमनुकर्षन्तं विमुक्तं सक्तमङ्गदे। तं पत्रविटपे लीनः पत्रपुष्पघनावृतः समीपमिव सङ्क्रान्तं निध्यातुमुपचक्रमे। अवेक्षमाणस्तु ततो ददर्श कपिकुञ्जरः रूपयौवनसम्पन्ना रावणस्य वरस्त्रियः। ताभिः परिवृतो राजा सुरूपाभिर्महायशाः। तन्मृगद्विजसङ्घुष्टं प्रविष्टः प्रमदावनं क्षीबो विचित्राभरणः शङ्कुकर्णो महाबलः। तेन विश्रवसः पुत्रः सदृष्टो राक्षसाधिपः। वृतः परमनारीभिस्ताराभिरिव चन्द्रमाः। तन्ददर्श महातेजास्तेजोवन्तं महाकपिः। रावणोऽयं महाबाहुरिति सञ्चिन्त्य वानरः। अवप्लुतो महातेजा हनुमान् मारुतात्मजः। स तथाप्युग्रतेजाः सन्निर्धूतस्तस्य तेजसा। पत्रगुह्यान्तरे सक्तो हनुमान् संवृतोऽभवत्। स तामसितकेशान्तां सुश्रोणीं संहतस्तनीं दिदृक्षुरसितापाङ्गामुपावर्तत रावणः। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 18 सर्गः। 19 सर्गः। तस्मिन्नेव ततः काले राजपुत्री त्वनिन्दिता रूपयौवनसम्पन्नं भूषणोत्तमभूषितं। ततो दृष्ट्वैव वैदेही रावणं राक्षसाधिपं प्रावेपत वरारोहा प्रवाते कदली यथा। आच्छाद्योदरमूरुभ्यां बाहुभ्यां च पयोधरौ उपविष्टा विशालाक्षी रुदन्ती वरवर्णिनी। दशग्रीवस्तु वैदेहीं रक्षितां राक्षसीगणैः। ददर्श सीतां दुःखार्तां नावं सन्नामिवार्णवे। असंवृतायामासीनां धरण्यां संशितव्रतां छिन्नां प्रपतितां भूमौ शाखामिव वनस्पतेः। मलमण्डनचित्राङ्गीं मण्डनार्हाममण्डितां मृणालीपङ्कदिग्धेव विभाति न विभाति च। समीपं राजसिंहस्य रामस्य विदितात्मनः सङ्कल्पहयसंयुक्तैर्यान्तीमिव मनोरथैः। शुष्यन्तीं रुदतीमेकां ध्यानशोकपरायणां दुःखस्यान्तमपश्यन्तीं रामां राममनुव्रतां। वेष्टमानां तथाविष्टां पन्नगेन्द्रवधूमिव धूप्यमानां ग्रहेणेव रोहिणीं धूमकेतुना वृत्तशीलकुले जातामाचारवति धार्मिके पुनः संस्कारमापन्नां जातामिव च दुष्कुले अभूतेनापवादेन कीर्तिं निपतितामिव आम्नायानामयोगेन विद्यां प्रशिथिलामिव सन्नामिव महाकीर्तिं श्रद्धामिव विमानितां पूजामिव परिक्षीणामाशां प्रतिहतामिव आयतीमिव विध्वस्तामाज्ञां प्रतिहतामिव दीप्तामिव दिशङ्काले पूजामपहृतामिव पद्मिनीमिव विध्वस्तां हतशूराञ्चमूमिव प्रभामिव तमोध्वस्तामुपक्षीणामिवापगां वेदीमिव परामृष्टां शान्तामग्निशिखामिव पौर्णमासीमिव निशां राहुग्रस्तेन्दुमण्डलाम् उत्कृष्टपर्णकमलां वित्रासितविहङ्गमां हस्तिहस्तपरामृष्टामाकुलां पद्मिनीमिव पतिशोकातुरां शुष्कां नदीं विस्रावितामिव परया मृजया हीनां कृष्णपक्षनिशामिव सुकुमारीं सुजाताङ्गीं रत्नगर्भगृहोचितां तप्यमानामिवोष्णेन मृणालीमचिरोद्धृतां गृहीतामालितां स्तम्भे यूथपेन विना कृतां निःश्वसन्तीं सुदुःखार्तां गजराजवधूमिव एकया दीर्घया वेण्या शोभमानामयत्नतः नीलया नीरदापाये वनराज्यामहीमिव उपवासेन शोकेन ध्यानेन च भयेन च परिक्षीणां कृशां दीनामल्पाहारां तपोधनाम् आयाचमानां दुःखार्तां प्राञ्जलिं देवतामिव भावेन रघुमुख्यस्य दशग्रीवपराभवम् समीक्षमाणां रुदतीमनिन्दितां सुपक्ष्मतां रायतशुक्ललोचनाम् अनुव्रतां राममतीव मैथिलीं प्रलोभयामास वधाय रावणः। इत्यार्षे श्रीमद्रामायणे सुन्दरकाण्डे एकोनविंशः सर्गः। विंशः सर्गः। सतां परिवृतां दीनां निरानन्दां तपस्विनीं साकारैर्मधुरैर्वाक्यैर्न्यदर्शयत रावणः। मां दृष्ट्वा नागनासोरो गुहमानास्तनोदरम् अदर्शनमिवात्मानं भयान्नेतुं त्वमिच्छसि। कामये त्वां विशालाक्षि बहुमन्यस्व मां प्रिये। सर्वाङ्गगुणसम्पन्ने सर्वलोकमनोहरे नेह किञ्चिन्मनुष्या वा राक्षसाः कामरूपिणः। व्यपसर्पतु ते सीते भयं मत्तः समुत्थितं। स्वधर्मो रक्षसां भीरो सर्वथैव न संशयः। गमनं वा परस्त्रीणां हरणं सम्प्रमथ्य वा। एवञ्चैतदकामान्तु न त्वां स्प्रक्ष्यामि मैथिली। कामं कामः शरीरे मे यथा कामं प्रवर्तताम्। देवि नेह भयं कार्यं मयि विश्वसिहि प्रिये। प्रणयस्व च तत्त्वेन मैवं भूशोकलालसा। एकवेणीधराशय्या ध्यानं मलिनमम्बरम्। अस्थानेऽप्युपवासश्च नैतान्यौपायिकानि ते। विचित्राणि च माल्यानि चन्दनान्यगरूणि च। विविधानि च वासांसि दिव्यान्याभरणानि च। महार्हाणि च पानानि शयनान्यासनानि च। गीतं नृत्तं च वाद्यं च लभ मां प्राप्य मैथिली। स्त्रीरत्नमसि मैवं भूः कुरु गात्रेषु भूषणम्। मां प्राप्य हि कथं नु स्यास्त्वमनर्हासु विग्रहे। इदं ते चारु सञ्जातं यौवनं व्यतिवर्तते। यदतीतं पुनर्नैति स्रोतः शीघ्रमपामिव। त्वां कृत्वोपरतो मन्ये रूपकर्ता स विश्वसृक्। न हि रूपोपमा त्वन्या तवास्ति शुभदर्शने। त्वां समासाद्य वैदेही रूपयौवनशालिनी। कः पुमानतिवर्तेत साक्षादपि पितामहः। यद्यत् पश्यामि ते गात्रं शीतांशुसदृशानने। तस्मिंस्तस्मिन् पृथुश्रोणी चक्षुर्मम निबध्यते। भव मैथिलि भार्या मे मोहमेनं विसर्जय। बह्वीनामुत्तमस्त्रीणामाहृतानामितस्ततः। सर्वासामेव भद्रन्ते ममाग्रमहिषी भव। लोकेभ्यो यानि रत्नानि सम्प्रमथ्याहृतानि वै। तानि मे भीरु सर्वाणि राज्यं चैतदहं च ते। विजित्य पृथिवीं सर्वां नानानगरमालिनीं। जनकाय प्रदास्यामि तव हेतोर्विलासिनी। नेह पश्यामि लोकेऽन्यं यो मे प्रतिबलो भवेत्। पश्य मे सुमहद्वीर्यमप्रतिद्वन्द्वमाहवे। असकृत्संयुगे भग्ना मया विमृदितध्वजाः। अशक्ताः प्रत्यनीकेषु स्थातुं मम सुरासुराः। इच्छमां क्रियतामद्य प्रतिकर्म तवोत्तमम्। सप्रभाण्यवसज्यन्तां तवाङ्गे भूषणानि च। साधु पश्यामि ते रूपं संयुक्तं प्रतिकर्मणा। प्रतिकर्माभिसंयुक्ता दाक्षिण्येन वरानने। भुङ्क्ष्व भोगान् यथा कामं पिब भीरुरमस्व च। यथेष्टं च प्रयच्छत्वं पृथिवीं वा धनानि च। ललस्व मयि विस्रब्धा धृष्टमाज्ञापयस्व च। मत्प्रसादाल्ललन्त्याश्च ललन्तां बान्धवास्तव। ऋद्धिं ममानुपश्यत्वं श्रियं भद्रे यशश्च मे। किं करिष्यसि रामेण सुभगे चीरवाससा। निक्षिप्तविजयो रामो गतश्रीर्वनगोचरः। व्रतीस्थण्डिलशायी च शङ्के जीवति वा न वा। न हि वैदेहि रामस्त्वां द्रष्टुं वाप्युपलप्स्यते। पुरोबलाकैरसितैर्मेघैर्ज्योत्स्नामिवावृताम्। न चापि मम हस्तात्त्वां प्राप्तुमर्हति राघवः। हिरण्यकशिपुः कीर्तिमिन्द्रहस्तगतामिव। चारुस्मिते चारुदति चारुनेत्रे विलासिनि। मनोहरसि मे भीरो सुपर्णः पन्नगं यथा। क्लिष्टकौशेयवसनां तन्वीमप्यनलङ्कृतां। त्वां दृष्ट्वा स्वेषु दारेषु रतिं नोपलभाम्यहम्। अन्तःपुरनिवासिन्यः स्त्रियः सर्वगुणान्विताः। यावन्त्यो मम सर्वासामैश्वर्यं कुरु जानकी। मम ह्यसितकेशान्ते त्रैलोक्यप्रवरा स्त्रियः। तास्त्वां परिचरिष्यन्ति श्रियमप्सरसो यथा। यानि वैश्रवणे शुभ्रू रत्नानि च धनानि च। तानि लोकांश्च शुश्रोणि मां च भुङ्क्ष्व यथा सुखम्। न रामस्तपसा देवी न बलेन न विक्रमैः। न धनेन मया तुल्यस्तेजसा यशसापि वा। पिब विहर रमस्व भुङ्क्ष्व भोगान्। धननिचयं प्रदिशामि मेदिनीं च। मयि ललललने यथा सुखं त्वं। त्वयि च समेत्य ललन्तु बान्धवास्ते। कुसुमिततरुजालसन्ततानि भ्रमरयुतानि समुद्रतीरजानि। कनकविमलहारभूषिताङ्गी विहर मया सह भीरुकाननानि। इत्यार्षे श्रीमद्रामायणे सुन्दरकाण्डे विंशः सर्गः। एकविंशः सर्गः। तस्य तद्वचनं श्रुत्वा सीता रौद्रस्य रक्षसः। आर्तादीनस्वरादीनं प्रत्युवाच शनैर्वचः। दुःखार्ता रुदती सीता वेपमाना तपस्विनी। चिन्तयन्ती वरारोहा पतिमेव पतिव्रता। तृणमन्तरतः कृत्वा प्रत्युवाच शुचिस्मिता। निवर्तय मनोमत्तः स्वजने क्रियतां मनः। न मां प्रार्थयितुं युक्तं सुसिद्धिमिव पापकृत्। अकार्यं न मया कार्यमेकपत्न्या विगर्हितं। कुलं सम्प्राप्तया पुण्यं कुले महति जातया। एवमुक्त्वा तु वैदेही रावणं तं यशस्विनी। राक्षसं पृष्ठतः कृत्वा भूयो वचनमब्रवीत्। नाहमौपायिकी भार्या परभार्या सती तव। साधु धर्ममवेक्षस्व साधु साधु व्रतञ्चर। यथा तव तथान्येषां दारा रक्ष्या निशाचर। आत्मानमुपमां कृत्वा स्वेषु दारेषु रम्यताम्। अतुष्टं स्वेषु दारेषु चपलञ्चलितेन्द्रियं। नयन्ति निकृतिप्रज्ञं परदाराः पराभवम्। इह सन्तो न वासन्ति सतो वा नानुवर्तसे। तथा हि विपरीता ते बुद्धिराचारवर्जिता। वचो मिथ्या प्रणीतात्मा पथ्यमुक्तं विचक्षणैः। राक्षसानामभावाय त्वं वा न प्रतिपद्यसे। अकृतात्मानमासाद्य राजानमनये रतं। समृद्धानि विनश्यन्ति राष्ट्राणि नगराणि च। तथेयं त्वां समासाद्य लङ्का रत्नौघसङ्कुला। अपराधात्तवैकस्य न चिराद्विनशिष्यति। स्वकृतैर्हन्यमानस्य रावणादीर्घदर्शिनः। अभिनन्दन्ति भूतानि विनाशे पापकर्मणः। एवं त्वां पापकर्माणं वक्ष्यन्ति निकृता जनाः। दिष्ट्यैतद्व्यसनं प्राप्तो रौद्र इत्येव हर्षिताः। शक्या लोभयितुं नाहमैश्वर्येण धनेन वा। अनन्या राघवेणाहं भास्करेण प्रभा यथा। उपधाय भुजन्तस्य लोकनाथस्य सत्कृतं। कथन्नामोपधास्यामि भुजमन्यस्य कस्यचित्। अहमौपायिकी भार्या तस्यैव वसुधापतेः। व्रतस्नातस्य विप्रस्य विद्येव विदितात्मनः। साधु रावण रामेण मां समानय दुःखिताम्। वने वशितया सार्धं करेण्वेव गजाधिपम्। मित्रमौपायिकं कर्तुं रामस्थानं परीप्सता। वधञ्चानिच्छता घोरं त्वयासौ पुरुषर्षभः। विदितः स हि धर्मज्ञः शरणागतवत्सलः। तेन मैत्री भवतु ते यदि जीवितुमिच्छसि। प्रसादयस्व त्वं चैनं शरणागतवत्सलं। मां चास्मै नियतो भूत्वा निर्यातयितुमर्हसि। एवं हि ते भवेत् स्वस्ति सम्प्रदाय रघूत्तमे। अन्यथा त्वं हि कुर्वाणो वधं प्राप्स्यसि रावण। वर्जयेद्वज्रमुत्सृष्टं वर्जयेदन्तकश्चिरं। त्वद्विधन्तु न संक्रुद्धो लोकनाथः स राघवः। रामस्य धनुषः शब्दं श्रोष्यसि त्वं महास्वनं। शतक्रतुविसृष्टस्य निर्घोषमशनेरिव। इह शीघ्रं सुपर्वाणो ज्वलितास्या इवोरगाः। इषवो निपतिष्यन्ति रामलक्ष्मणलक्षणाः। रक्षांसि परिनिघ्नन्तः पुर्यामस्यां समन्ततः। असम्पातं करिष्यन्ति पतन्तः कङ्कवाससः। राक्षसेन्द्रमहासर्पान् स रामगरुडो महान्। उद्धरिष्यति वेगेन वैनतेय इवोरगान्। उपनेष्यति मां भर्ता त्वत्तः शीघ्रमरिन्दमः। असुरेभ्यः श्रियं दीप्तां विष्णुस्त्रिभिरिव क्रमैः। जनस्थाने हतस्थाने निहते रक्षसां बले। अशक्तेन त्वया रक्षः कृतमेतदसाधु वै। आश्रमन्तु तयोः शून्यं प्रविश्य नरसिंहयोः। गोचरङ्गतयोर्भ्रात्रोरपनीता त्वयाधम। न हि गन्धमुपाघ्राय रामलक्ष्मणयोस्त्वया। शक्यं सन्दर्शने स्थातुं शुनाशार्दूलयोरिव। तस्य ते विग्रहे ताभ्यां युगग्रहणमस्थिरं। वृत्रस्येवेन्द्रबाहुभ्यां बाहोरेकस्य विग्रहे। क्षिप्रं तव स नाथो मे रामः सौमित्रिणा सह। तोयमल्पमिवादित्यः प्राणानादास्यते शरैः। गिरिं कुबेरस्य गतोऽथ वालयं। सभां गतो वा वरुणस्य राज्ञः। असंशयं दाशरथेर्न मोक्ष्यसे। महाद्रुमः कालहतोशनेरिव। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे एकविंशः सर्गः। द्वाविंशः सर्गः। सीताया वचनं श्रुत्वा परुषं राक्षसाधिपः। प्रत्युवाच ततः सीतां विप्रियं प्रियदर्शनां। यथा यथा सान्त्वयिता वश्यस्त्रीणां तथा तथा। यथा यथा प्रियं वक्ता परिभूतस्तथा तथा। सन्नियच्छति मे क्रोधं त्वयि कामः समुत्थितः। द्रवतो मार्गमासाद्य हयानिव सुसारथिः। वामः कामो मनुष्याणां यस्मिन् किल निबध्यते। जने तस्मिंस्त्वनुक्रोशः स्नेहश्च किल जायते। एतस्मात् कारणान्न त्वां घातयामि वरानने। वधार्हामवमानार्हां मिथ्या प्रव्रजिते रतां। परुषाणीह वाक्यानि यानि यानि ब्रवीषि मां। तेषु तेषु वधो युक्तस्तव मैथिलि दारुणः। एवमुक्त्वा तु वैदेहीं रावणो राक्षसाधिपः। क्रोधसंरम्भसंयुक्तः सीतामुत्तरमब्रवीत्। द्वौ मासौ रक्षितव्यौ मे योऽवधिस्ते मया कृतः। ततः शयनमारोह मम त्वं वरवर्णिनि। ऊर्ध्वं द्वाभ्यां तु मासाभ्यां भर्तारं मामनिच्छतीं। मम त्वां प्रातराशार्थमालभन्ते महानसे। तां तर्ज्यमानां सम्प्रेक्ष्य राक्षसेन्द्रेण जानकीं। देवगन्धर्वकन्यास्ता विषे दुर्विकृते क्षणाः। ओष्ठप्रकारैरपरा वक्त्रनेत्रैस्तथा पराः। सीतामाश्वासयामासुस्तर्जितां तेन रक्षसा। ताभिराश्वासिता सीता रावणं राक्षसाधिपम्। उवाचात्महितं वाक्यं वृत्तशौण्डीर्यगर्वितम्। नूनं न ते जनः कश्चिदस्ति निःश्रेयसे स्थितः। निवारयति यो न त्वां कर्मणोऽस्माद्विगर्हितात्। मां हि धर्मात्मनः पत्नीं शचीमिव शचीपतेः। त्वदन्यस्त्रिषु लोकेषु प्रार्थयेन्मनसापि कः। राक्षसाधम रामस्य भार्याममिततेजसः। उक्तवानसि यत्पापं क्व गतस्तस्य मोक्ष्यसे। यथा दृप्तश्च मातङ्गः शशश्च सदृशो युधि। तथा मातङ्गवद्रामस्त्वन्नीचः शशवत्स्मृतः। सत्त्वमिक्ष्वाकुनाथं वै क्षिपन्निह न लज्जसे। चक्षुषोर्विषयन्तस्य न तावदुपगच्छसि। इमे ते नयने क्रूरे विरूपे कृष्णपिङ्गळे। क्षितौ न पतिते कस्मान्मामनार्यनिरीक्षितः। तस्य धर्मात्मनः पत्नीं स्नुषां दशरथस्य च। कथं व्याहरतो मां ते न जिह्वा व्यवशीर्यते। असन्देशात्तु रामस्य तपसश्चानुपालनात्। न त्वां कुर्मि दशग्रीव भस्म भस्मार्हतेजसा। नापहर्तुमहं शक्या त्वया रामस्य धीमतः। विधिस्तव वधार्थाय विहितो नात्र संशयः। शूरेण धनदभ्रात्रा बलैः समुदितेन च। अपोह्य रामं कस्माद्धि दारचौर्यं त्वया कृतं। सीताया वचनं श्रुत्वा रावणो राक्षसाधिपः। विवृत्य नयनी क्रूरे जानकीमन्ववैक्षत। नीलजीमूतसङ्काशो महाभुजशिरोधरः। सिंहसत्त्वगतिः श्रीमान् दीप्तजिह्वाग्रलोचनः। चलाग्रमकुटप्रांशुश्चित्रमाल्यानुलेपनः। रक्तमाल्याम्बरधरस्तप्ताङ्गदविभूषणः। श्रोणिसूत्रेण महता मेचकेन सुसंवृतः। अमृतोत्पादनद्धेन भुजगेनेव मन्दरः। ताभ्यां सपरिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः। शुशुभे चलसङ्काशः शृङ्गाभ्यामिव मन्दरः। तरुणादित्यवर्णाभ्यां कुण्डलाभ्यां विभूषितः। रक्तपल्लवपुष्पाभ्यामशोकाभ्यामिवाचलः। सकल्पवृक्षप्रतिमो वसन्त इव मूर्तिमान्। श्मशानचैत्यप्रतिमो भूषितोऽपि भयङ्करः। अवेक्षमाणो वैदेहीं कोपसंरक्तलोचनः। उवाच रावणः सीतां भुजङ्ग इव निःश्वसन्। अनयेनाभिसम्पन्नमर्थहीनमनुव्रते। नाशयाम्यहमद्य त्वां सूर्यः सन्ध्यामिवौजसा। इत्युक्त्वा मैथिलीं राजा रावणः शत्रुरावणः। सन्दिदेश ततः सर्वा राक्षसीर्घोरदर्शनाः। एकाक्षीमेककर्णां च कर्णप्रावरणां तथा गोकर्णीं हस्तिकर्णीं च लम्बकर्णीमकर्णिकाम्। हस्तिपाद्यश्वपाद्यौ च गोपादीं पादचूलिकाम्। एकाक्षीमेकपादीं च पृथुपादीमपादिकाम्। अतिमात्रशिरोग्रीवाम् अतिमात्रकुचोदरीम्। अतिमात्रास्य नेत्रां च दीर्घजिह्वामजिह्विकाम्। अनासिकां सिंहमुखीं गोमुखीं सूकरीमुखीं। यथा मद्वशगा सीता क्षिप्रं भवति जानकी। तथा कुरुत राक्षस्यः सर्वाः क्षिप्रं समेत्य च। प्रतिलोमानुलोमैश्च सामदानादिभेदनैः। आवर्जयत वैदेहीं दण्डस्योद्यमनेन च। इति प्रतिसमादिश्य राक्षसेन्द्रः पुनः पुनः। काममन्युपरीतात्मा जानकीं पर्यतर्जयत्। उपगम्य ततः शीघ्रं राक्षसी ध्यानमालिनी। परिष्वज्य दशग्रीवमिदं वचनमब्रवीत्। मया क्रीड महाराज सीतया किं तवानया। विवर्णया कृपणया मानुष्या राक्षसेश्वर। नूनमस्या महाराज न दिव्यान् भोगसत्तमान्। विदधात्यमरश्रेष्ठस्तव बाहुबलार्जितान्। अकामां कामयानस्य शरीरमुपतप्यते। इच्छन्तीं कामयानस्य प्रीतिर्भवति शोभना। एवमुक्तस्तु राक्षस्य समुत्क्षिप्तस्ततो बली। प्रहसन्मेघसङ्काशो राक्षसः संयवर्तत। प्रस्थितः स दशग्रीवः कम्पयन्निव मेदिनीं। ज्वलद्भास्करवर्णाभं प्राविवेशनिवेशनम्। देवगन्धर्वकन्याश्च नागकन्याश्च सर्वतः। परिवार्य दशग्रीवं विविशुस्तं गृहोत्तमम्। समैथिलीं धर्मपरामवस्थितां प्रवेपमानां परिभर्त्स्य रावणः। विहाय सीतां मदनेन मोहितः स्वमेव वेश्म प्रविवेश भास्वरम्। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे द्वाविंशः सर्गः।